दृश्यते श्रूयते पिवा सर्वं व्याप्य नारायणस्थितः समवें कविगं समुद्रेन्दं विश्वसम्भवम् सर्वकोशप्रदेकाशकं हृदयं चाप्यलोमुखम् अतोऽधिष्ठावशश्चान्तेनाभ्यः प्रतिष्ठते कालमादाकुलं घाते विश्वस्यायतनं महतो सन्ततिकं शिलावस्तिलं वत्या कोशिदन्यः तस्यान्ते शिशरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्यैर्महानग्निर्विश्वार्तर्विश्वतोमुखः श्रेयोर्त्वपदश्चायैरस्मयः सन्धुन्तदा तस्य मध्ये वह्निशिखा अनीयोर्वायुः नीवारशोकवर्तनिरे वेदावासस्तनोऽपि मा ब्रह्मसचिवस्तः नित्रेन्द्रसरोऽक्षरः परमस्वरा तद्वायुः तच्चित्तम् सद्गुरो नमः तं यज्ञस्तं वडकारस्तं इन्द्रस्तं विष्णुत्वं रुद्रत्वं ब्रह्मत्वं प्रजापति राजाधिराजाधिभयताये कामान् कामकामाय भव्यम् मे राज वै श्रवणाय ॐ स्वस्ति साम्राज्यं भोज्यं मालवेशं राज्यं समन्तपर्यायेषान्धाता परार्था तदप्यश्लोको विजीतो मर्तः परमेष्टारो मर्तस्यासङ्ग्रहे अदैतं विष्णवे च निर्वपतिः यज्ञदेवान्तप्रतिष्ठते विष्णवे स्वाहा यज्ञाय स्वाहा तन्नो दन्ते प्रचोदयात् तन्नो विष्णु प्रचोदयात् तन्नो मानि प्रचोदयात् पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ज्ञायकाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् देव्यै च विद्महे सर्वसिद्ध्यै च धीमहि तन्नो मानि प्रचोदयात् हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् देवताय विद्महे परमसिद्ध्यै च धीमहि नागदेव प्रचोदयात् सर्वविद्यानां सरस्वरूपाणां ब्रह्मादि ब्रह्मयोनि पूजा समये वेदोक्तधूनं दर्शपाञ्जलिं समर्पयामि आत्मप्रतिसंस्कारं न्यायिकानि वा परिमाणानि पापोहं पापकर्माणां पापात्मावाप्नोमि प्रायिमामयामि शरणागतवस्त्र अन्यदा शरणं नास्ति त्वं साष्टाङ्गं नमस्कारान् समर्पयामि
श्रावयामि पूजा यत्रमान् श्रावयामि रामराज विजयामि गीतं श्रावयामि गजानारोहयामि अश्वानारोहयामि आन्दोलिकानारोहयामि समस्त राजोपचार देवोपचार चित्तोपचार यत्रोपचार तन्त्रोपचार मानसोपचार सायंकाल प्रदोष पूजे भगवान सर्वाभ्यः यस्य पूजायां पूजां क्रियायो यूनं सम्पूर्णदायानि सत्योनि नमस्तं तत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत्तदुमया देवी भगवतस्वे श्री नागदेवता प्रतिष्ठापनान्तत्वेन प्रथम वार्षिकोत्सव सन्दर्भे प्रथम दिवस सायंकाल प्रदोष पूजे भगवान सर्वाभ्यः सर्वं श्री नागदेवता देवता चरणारविन्दात्मस्तु शरण्ये शरदो वर्तमान चमेगो बोधि शरमति शरण्ये ब्रह्मयो वरदेना वर्तयन्ति शरमेरमेवात्मानं भवति शरमनन्तं भवति शरमैश्वर्यं भवति शरमति शरण्ये ब्रह्मयो अद्य तस्मिन् यस्यैव वक्तेन्द्र यस्यैवं विदिशोऽग्निहोत्रं जुह्वते मौचीनये एवं वेद शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति जय बोलो जगदम्बा माता की जय बोलो भवानी माता की जय बोलो कनकदुर्गा माता की जय बोलो नागदेवता माता की धर्मस्य विजयोस्तु धर्मस्य अधर्मस्य नाशोस्तु अधर्मस्य प्राणिषु सद्भावना प्राणिषु लोका समस्ता